शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्रीसाम्बदा शिवस्वरूपाय चन्द्रमौळीश्वर प्रसाद सिद्ध्यर्थे अभिषेके विनियोगः। ओम अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनेभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः षोडशवसुधात्मने अनामिकाभ्यां नमः ज्योतिष्टोमात्मने अमिष्टिकाभ्यां नमः सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने हृदये स्वाहा चातुर्मास्यात्मने शिखायै वषटे निरूढवसुन्धात्मने कवचाय हुं ज्योतिष्टोमात्मने नेत्रत्रयाय वषटे सर्वकृत्वात्मने अस्त्राय षटे भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् आपातालभस्तलान्तभवन ब्रह्माण्डमादिस्फुरत् ज्योतिष्पाडियलिङ्गमौलिगणसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्रथमेहमेहमणिकं रुद्राणवागाञ्जवन् ध्याये दीक्षितस्तये ध्रुवं विप्राभिषिञ्जे शिवं ब्रह्माण्डं व्याप्तदेहाभसतिमरुजाभासमानाभुजङ्गैः कण्ठे कालाकृतादण्डहस्ताः रक्षा रुद्राक्षमाला प्रकटितविभवा शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवान् प्रयच्छन्ति सौख्यम् संचमे मयस्तमे प्रियञ्चमे न कामस्तमे कामस्तमे सौमनसस्तमे भद्रञ्चमे श्रेयस्तमे वस्यस्तमे यशस्तमे भगस्तमे द्रविञ्चमे दन्ताचमे सत्ताचमे क्षेमस्तमे धैर्यस्तमे विश्वञ्चमे महत्तमे संविच्चमे ज्ञात्रञ्चमे सूक्ष्ममे प्रदोषमे धीरञ्चमे नयश्चम मृदञ्चमे मृदञ्चमे क्ष्मञ्चमे नामयच्चमे दीर्घादुष्टमे दीर्घायुष्टञ्चमे मित्रञ्चमे भयञ्चमे सुगञ्चमे जयनञ्चमे शूषाचमे सुदिनञ्चमे शान्ति शान्ति शान्तिः। ओम नमो भगवते रुद्राय नमस्ते रुद्रन्यभूतो दैषवे नमः नमस्ते स्तुधन्वने बाहुभ्यामुदते नमः या दैष शिवतमाशमं बभूवते धनुः शिवाजरव्याया तदया नो रुद्रवृया या ते रुद्रशिवाधनुरघोरा पापकाशिनी दयानस्तनुवाचन्तमया गिरिषन्दाभिजागशीः यामिषं गिरिषन्दहस्ते विभर्षस्तमे शिवाञ्जलित्रदां कुरुमाहिंसे कुरुषञ्जगत् शिवेन वसदास्वाजनिषाच्चावधामसे यथा नः सर्वमिज्जगदेक्ष्मं सुमनहासते अभ्यवोतदिवक्ता प्रथमो दैव्याभिषेके अनेकश्च सर्वान् जम्भयन् सर्वाश्रयाभिधाम्यः असौयस्ताम्रो अर्णोदवभ्रस्सु मङ्गलः ये चैमागुं रुद्राभितो दिक्षश्रुता सहस्रशो वैभागुं हेतयीमहे असंयो सर्पदिनीलग्रीवो विलोहितः उदैनं गोपादृषणन्दृषणन्दहार्यः उदैनं विश्वाभूतानि दृष्टजातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीनुषे अथो ये अस्य दत्तानो हन्तेभ्यो नमः प्रमुदधन्मनस्तौ भयोराग्नियोज्यां याश्च देहस्तेषवः पराता भगवोप अवदत्यधनुस्त्वं सहस्राक्षते हृदे निषेद्य सल्यानां मुखाशिवो न सुमना भव वेद्यन्दनकपतिना विशल्यो बाणवामुदा अयेषन्नस्येष आभुरस्य निषङ्गतिः या देहेतिर्मे दुष्टमहस्ते बभूवते तनुः तया अस्मान् विश्वदस्तमयक्ष्मया परिभुजा नमस्ते अस्त्वाविधायाना तदाय दृष्टवे उभाभ्यां मुदते नमो बाहुभ्यां तव धन्वने परिदे धन्वनो हेतिरस्मान् प्रणक्तु विश्वतः असौ हृदित्वाहे अस्मिन् निदेहितं नमो हिरण्यबाहवे सेनान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमस्तस्मिञ्जराय तुषीमते प्रदीनां पतये नमो नमो बभ्रुषाय विद्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तदाभिने क्षेत्राणां पतये नमो नमः सूताय हञ्जायमनानां पतये नमो नमः रोगिदाय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे मानिदाय वृक्षाणां पतये नमो नमो भवन्तये वायुस्मृताय औषधीनां पतये नमो नमो उच्चैर्घोषाय ग्रन्थयते वतीनां पतये नमो नमो विष्णवेदाधिरावते सुतनां पतये नमः नमः सहमानायिनीं व्याधिनीनां पतये नमो नमः सुखभाय विषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिने पुष्कराणां पतये नमो नमो वज्रदे परिवज्रदे स्थायुनां पतये नमो नमो निजरवे विजरायारण्यानां पतये नमो नमस्त्रिकादिभ्यो जिघागुं सभ्यो मष्टदां पतये नमो नमो धनभ्यो निकृञ्जरभ्य प्रगृन्दानां पतये नमो नमो विष्णीषणे गिरिधराय कुलिञ्जानां पतये
नमो नमः ईशमभ्यो दन्दाविभ्यश्चवो नमो नमः आदन्दानेभ्यः प्रविदानेभ्यश्चवो नमो नमः सद्योऽंसुजभ्यश्चवो नमो नमः सिद्ध्यभ्यश्चवो नमो नमः आसीनेभ्यश्चयानेभ्यश्चवो नमो नमः स्वभद्भ्यो जाग्रद्भ्यश्चवो नमो नमः स्तिष्ठभ्यो धावद्भ्यश्चवो नमो नमः सभाभ्यश्चवो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्चवो नमः नमः आव्याधिनेभ्यो विविध्यन्तेभ्यश्चवो नमो नमः उगणाभ्यस्त्रुभुमतेभ्यश्चवो नमो नमः कृक्षेभ्यो कृतपतिभ्यश्चवो नमो नमः राजेभ्यो राघवतिभ्यश्चवो नमो नमः गणेभ्यो गणपतिभ्यश्चवो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः महद्धातुलयेभ्यश्चवो नमो नमः रथिभ्यो रथेभ्यश्चवो नमो नमः रथेभ्यो रथपतिभ्यश्चवो नमो नमः सेनाभ्यश्चेनानिभ्यश्चवो नमो नमः क्षत्रभ्यश्चन्द्रेभ्यश्चवो नमो नमः स्तक्षभ्यस्कारेभ्यश्चवो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्चवो नमो नमः ऋग्भ्यश्चवो नमो नमः मृगैभ्यश्वनिभ्यश्चवो नमो नमः स्वप्यस्वपतिभ्यश्चवो नमः नमो भवाय च रुद्राय नमः सर्वाय तमशपतये च नमो नीलग्रीवाय श्रीकण्ठाय नमः कवरत्ने प्रचित्तकेशाय च नमः सहस्राक्षाय च सतधन्वने च नमो गिरिशाय च विविष्टाय च नमो मेरुत्तमाय जयनुमते च नमो ह्रस्वाय च वामनाय च नमो भद्रेय च मरीये नमो वृद्धाय संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः अग्रेयाजराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्ध्वाय च वसुन्याय च नमः स्रोतस्याय च दीर्घाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमः मध्यमाय च वल्भाय च नमः जहन्याय च बुद्ध्याय च नमः सौभ्याय च सत्याय च नमः याम्याय च क्षेम्याय च नमः रुर्जाय च हर्याय च नमः श्लोक्याय च अवसान्याय च नमः आवरण्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आत्मेयाय च राजदूताय च नमः शूराय च विन्दते च नमः वर्मणे च वरोधने च नमः बिल्बिने च कवचने च नमः सुदाय च शुद्धरेणाय च नमो दुन्दुभ्याय च अनन्याय च नमो दृढमे च प्रभृताय